ओम श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्याय विनियोगः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छन्दः नंदा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः। अथ ध्यानम्। खड्गम् चक्रदेशु चाप परिघान् शूलम् भशुण्डी शिरः शङ्खम् सन्दधतीम् क्रयस्त्रीनयनाम् सर्वाङ्गभूषावृताम् नीलाशम् दुतिमास्य पाददशकाम् सेवे महाकालिकाम् इयामस्तौत्स्वपिते हरौ कमलजौ हन्तुम् मधुम् कैटभम्। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यते अष्टमः निशामय तदुत्पत्तिम् विस्तराद् गदतोमम् महामायानुभावेन यथा मनन्त्राधिपः स बभूव महाभागः सावर्णिस्तन्योरभे स्वारोचिषे अन्तरे पूर्वम् चैत्रवंशमुद्भवा सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पाल्यतः सम्यक् प्रजः पुत्राणि वौरसान् बभूवु शत्रवो भूपा कोलाभिध्वंसनस्तदा तस्य तैर्भवत् युद्धमति प्रबल दण्डिनः न्यूनैरपि सतैर्युद्धे कोलाभिध्वंसभिर्जितः ततः स्वपरमायातो निजदेशाधिपो अभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः केशो बलम् चापहृतम् तत्रापि स्वपुरे ततो मृगया व्याजेन हृत्स्वाम्यः स भूपतिः एकाकी है मारुह्य जगाम गहनम् वनम् सा तत्राश्रम मद्राक्षीर् द्विजवरस्य मेधसः प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्यौ कश्चित् सकालम् च मुनिना तेन सत्कृतः इतश्चेतश्विचरन् तस्मिन् मुनिवराश्रमे सो अचिन्त्यत्तदा तत्र ममात्वा कृष्टचेतनः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरोम् हि तत् मद्भृत्यैस्तैर्सद्भृत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरी वशम् यातः कान् भोगानुप्लपस्यते ये ममानुगता नित्यम् प्रसाद धन भोजनैः अनुवृत्तिम् ध्रुवम् ते अद्य कुर्वन्त्यन्यमहीमिताम् असम्यग् व्ययशीलैस्तैः कुर्वद्भिः सततम् व्ययम् सञ्चितः स्वति दुःखेन क्षयम् केशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राशमाभ्यासे वैश्मेकम् ददर्शसः सापृष्टस्तेन कस्त्वम् वो हेतुश्चागमने यत्र कः सशोक इव कस्मात्त्वम् दुर्मना इव लक्ष्यसे इत्याकरण वचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच तम् वैश्यः प्रश्रयावनतो नृपम् वैश्योवाच समाधिर्नाम वैश्यो अहम् उत्पन्नो धनिनाम् कुले पुत्रदारैर्निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनर्दारैः पुत्रैरादाय मे धनम् वनम् अभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सो अहम् न वेद्मि पुत्राणाम् कुशलातमिकाम् प्रवृत्तिम् स्वजनानाम् च दाराणाम् चात्र संस्थितः किम् नु तेषाम् गृहे क्षेमम् अक्षेमम् किम् नु साम्प्रतम् कथम् ते किम् नु सद्वृता दुर्वृतः किम् नु मे सुतः। राजा उवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किम् भवता स्नेहम् अनुबध्नाति मानसम्। वैश्योवाच एमेतद् यथा प्राह भवानस्मद्गतम् वचः किम् करोमि न बध्नाति मम निष्ठुरताम् मनः यैः सन्त्यज्य पितृ स्नेहम् धनलुब्धैर्निराकृतः पतिस्वजनहार्दम् च हार्दि ते शिवेव मे मनः किम् मे तन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रवणम् चित्तम् विगुणेष्वपि बन्धुषु तेषाम् कृते मे निःश्वासो दौर्मनस्यम् च जायते करोमि किम् यन् मनस्तेष्व प्रीतिषु निष्ठुरम्। मार्कण्डेयोवाच ततस्तौ सहितो विप्र तम् मुनि समुपस्थितौ समाधिर्नाम वैश्यो असौ स च पार्थिवसत्तमः
कृत्वा तुतौ यथा न्यायम् यथार्हम् तेन संविदम् उद्विष्टौ कथा काचित् चक्रतुर्वैरश्व पार्थिवौ। राजोवाच भगवन्स्त्वामहम् इष्टुमिच्छामेकम् वदस्व तत् दुःखाय यन्मे मनसा स्वचित्ताय तताम् विना। मम त्वम् गतराजस्य राजङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किम तेन मुनिसत्त्वमम्। अयम् च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्जितः स्वजनेन च सन्त्यक्तेषु हार्दी तथाप्यति। एवमेस्तथाहम् च द्वावप्यत्यन्त दुःखितौ दृष्टिदोषे अपि विषये मम त्वाकृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्ति भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्त्रोर्विषयगोचरे विषयास्तमहाभाग याति चैवम् पृथक् पृथक्। दिवान्धा प्राणिनः केचित् रात्राबन्धा तथा परे केचिद्दिवा तथा रात्रौ प्राणिनास्तुल्यदृष्ट्या। ज्ञानिनो मनुजः सत्यम् किन्तु तेनाहि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानम् च तन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम्। मनुष्याणाम् यत्तेषाम् तुल्यमन्यत्तथोभयो ज्ञाने अपि सति पश्यैतान् पतङ्गाच्छावचञ्चुषु। कण्मोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुव्याघ्र साभिलाषा सुतान् प्रति। लोभात् प्रत्युपकाराय नन्वितान् किन्न पश्यति तथापि ममतावर्ते मोहगर्ते निपातितः। महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयाकार्यो योगनिद्रा जगत्पतेः। महामाया हरेश्चैक्षा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सः। बालादकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वम् जगदेच्चराचरम्। सैषा प्रसन्नता वरदा नृणाम् भवति मुक्तये स विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धे हेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् काहि सा देवी महामायेति याम् भवान् ब्रवीति कथम् उत्पन्ना सा कर्मायश्च किम् द्विज। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वम् श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदम् ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम् मम। देवानाम् कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यापविधीयते। योगनिद्राम् यदा विष्णुर्जगत्येकारणवीकृते आस्ति शेषमभिजत् कल्पान्ते भगवान् प्रभु। तदा द्वावसरौ घोरौ विख्यातौ मधुकैटवौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माण्मुद्यतौ। सनाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा त्वावसरौ चौग्रौ प्रसुप्तम् च जनार्दनम्। तुष्टावयोगनिद्राणाम् तामेकाग्रहृदस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयाम् विन्ध्येश्वरीम् जगद्धात्रीम् स्थिति संहारकारिणीम् निद्राम् भगवतीम् विष्णोरतुलाम् तेजसः प्रभु। ब्रह्मवाच त्वम् स्वाहा त्वम् स्वधा त्वम् हि वष्टकारासुरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थितः। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषितः त्वमेव सन्ध्या सावित्री त्वम् देवी जननी परा। त्वयैतत् धार्यते विश्वम् त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा। विसृष्टो सृष्टिरूपा त्वम् स्थितिरूपा च पालने तथा स्मृतिरूपान्ते जगतोऽस्य जगन्मये। महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी। प्रकृतिस्त्वम् च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा। त्वाम् श्रीस्त्वाम् ईश्वरी त्वम् ह्रीस्त्वम् बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वम् शान्तिक्षान्तिरेव च। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी वाणवशुण्डी परिगायुधा। सौम्या सौम्यत्राशेष सौम्येभ्यस्त्वति सुन्दरी
पराप्राणाम् परमाम् त्वमेव परमेश्वरि यत्किञ्चित् क्वचिदस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वम् किम् सतूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशम् नीता कस्त्वाम् स्तोतुमिहेश्वरः विष्णुः श्रीर्ग्रहणम् अहमीशानेव च कारितास्ते यतो अतस्त्वाम् कः स्तोतुम् शक्तिमान् भवेत् सा त्वमित्थम् प्रभावैः स्वैरुदारैर्दैवी संस्तुता मोहयैतो दुराधर्षावसरो मधुकैटवौ प्रबोधम् च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियातामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवम् स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुम् मधुकैटवौ नेत्रास्य नासिका बाहुः हृद्येभ्यस्तथो रसः निर्गम्य दर्शने तस्यौ ब्रह्मणो अव्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकारणवे अहिशैन्ना ततः सा ददृशै च तौ मधुकैटभौ दुरात्मानाम् अतिवीरपराक्रमौ क्रोधरक्ते क्षणाबन्तुम् ब्रह्माणम् जनितोद्यमौ समुत्थाय ततस्ताभ्याम् युधे भगवान् हरिः 5 वर्षसहस्राणि बाहुप्रहरणो विभुः ताभ्यप्यति ब्लोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरोस्मत्तौ त्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम बध्यावुभावपि किमन्येन वरेणात्र एतावद्धीवृत्तम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोकिताभ्याम् गदितो भगवान् कमलेक्षणः आवाम् जहि न यत्रोर्वि सलिलेन परिप्लुता ऋषिरुवाच तथैत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्नेन जघने शिरसीतयोः एमेषा समुत्पन्ना ब्रह्मणा संस्तुतास्त्वयम् प्रभामस्या देवास्तु भूया शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये मधुकैटवधो नाम प्रथमोऽध्यायः। ॐ श्री दुर्गायै नमः। अथ द्वितीयोऽध्यायः। विनियोगः। ॐ मध्यम चरित्रस्य विष्णुर्षिर्महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजम् वायुस्तत्त्वम् यजुर्वेदः स्वरूपम् श्रीमहालक्ष्मी प्रीत्यर्थम् मध्यम चरित्र जपे विनियोगः। अथ ध्यानम्। ॐ अक्षिक्सक्पर्शुम् गदेषु कुशलम् पद्मम् धनुषकुण्डिकाम् दण्डम् शक्तिमसिम् च चरम् जलजम् घण्टाम् सुराभाजनम् शूलम् पाशुदर्शने च दधतीम् हस्तैः प्रसन्नाननाम् सेवे सैर्भमर्दिनीम् हि महालक्ष्मी सरोजस्थिताम्। ॐ हरिम्। ऋषिरुवाच देवासुरमभूद्युद्धम् पूर्वमब्शतम् पुरा महिषे असुराणामधिपे देवानाम् च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यम् पराजितम् जित्वा च सकलान् देवानिन्द्रो अभून् महिषासुरः ततः पराजिता देवः पद्मयोनिम् प्रजापतिम् पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृतम् तयोस्तद्वन् महिषासुरचेष्टितम् 13 कथ्यामासुर्देवाभिभवविस्तरम् सुरेन्द्रागण्यनिलेन्दूनाम् यमस्य वर्णस्य च ऐलेषाम् चाधिकाराम् सा स्वमेवाधितिष्ठति स्वर्गान् निराकृतः सर्वे तेन देवगणा भुवि विचरन्ति यथा मृत्या महिषेण दुरात्मना एतद्वदः कथितम् सर्वममरारि विचेष्टितम् शरणम् वः प्रपन्नः स्मो वधस्तस्य विचिन्तयताम्। इत्थम् निशम्य देवानाम् वचांसि मधुसूदनः चकार कोपम् शम्भुश्च भ्रकुटीकुटिलाननौः ततो अतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम् महत्तेजो ब्रह्मणा शङ्करस्य च अयनेषाम् चैव देवानाम् शक्रादीनाम् शरीरतः
निर्गतं सुमहत्तेजस्तच्चैकं समगच्छत् अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं दद्रश्युस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तद्भून्नारी व्याप्तलोकत्रयं तुषा यदभूच्छाम्बभं तेजस्तेनाजायत्तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसः सौम्येन स्तनयोर्युग्मम् मध्यं चैन्द्रेण चाबभत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्य तेजसा पादौ तदुङ्गुल्योऽर्कतेजसः वसूनां चक्राङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्रजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावक तेजसा भ्रुवौ च सन्ध्योस्तेजः श्रवणावनलस्य च अयनेषां चैव देवानां सम्भवस्तेजसां शिवा तथा समस्तदेवानां तेजो राशि समुद्भवां तां विलोकमुदं प्रापुर्मरामहेशार्दितः शूलं शूलाद्विष्निष्कृष्य ददौ तस्यै पिनाद्धिक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशाद्मराधिपः ददौ तस्यै सहस्राक्षो घण्टमैरावताद्गजात् कालदण्डाद्युमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम् समस्त रोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चरम् च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिम् तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केयूरान् सरबाहुषु नूपरौ विमलौ तद्वद् ग्रैव्यक्मनुत्तमम् अङ्गुलीयकृत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुम् चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यम् च दंशनम् अमलान् पङ्कजाम् मालाम् शीर्षयूरसी चापराम् अदद्धजलधिस्तस्यै पङ्कजम् चातिशोभितम् हिमवानवाहनम् सिंहम् रत्नानि विविधानि च ददाव शून्यम् सूर्या पानपात्रम् धनाधिपः शेषश्च सर्वनागेषु महामणि विभूषितम् नागहारम् ददौ तस्यै धत्ते यः पृथ्वीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानितः ननाद्विच्चैः साट्टहासम् मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नम् आपूरितम् नभः अमायतातिमहता प्रतिशब्दो महानुभूत् चक्षुभुः सकलालोकः समुद्राश्च कम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधरः जयति देवाश्च मुदा तामुच्चुः सिंहवाहिनी तुष्टुवुर्मन्नश्चैनाम् भक्ति नम्रतात्मूर्तयः दृष्ट्वा समस्तम् संक्षुब्धम् त्रैलोक्यममरारयः सन्नदाखिल सैन्यास्ते सुमुत्तुस्थुरुदायुधः अह किमेदिति क्रोधादाभाष्य महिषासुरा अभ्यधावत् तम् शब्दम् अशेषैर्सुरैर्वृतः सा ददर्शततो देवीम् व्याप्तलोकत्रयीम् तुषा पादाक्रान्त्यानतभुवम् किरीटोल्लिखिताम्बराम् शोभिताशेषपातालाम् धनुर्जा निःस्वनेन ताम् दिशो भुज सहस्रेण समन्ताद्व्याप्य संस्थाम् ततः प्रवृत्ते युद्धम् तया देव्या सुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपित दिगन्तरम् महिषासुरसेनानीश्च चक्षुराक्षो महासुरः युयुधे चाम्रश्चान्यैश्चतुरङ्गबलान्वितः रथानाम् युतैः खड्विरुद्ग्राख्यो महासुरः अयुध्यता युतानाम् च सहस्रेण महाहनुः 50 नियुतैर्शिलोमा महासुरः अयुतानाम् शतैः खड्भिर्वाष्कलो युयुधेरणे गजबाजि सहस्रौ घेरन्नैकैः परिवारितः वृतो रथानाम् कोट्या च युद्धे तस्मिन् युध्यत् बिडालाख्यो अयुतानाम् च 50 युयुधे संयुगे तत्र रथानाम् परिवारितः अन्ये च तत्रायुत्सो रथनाग्यैर्वृतः युयुधु संयुगे देव्या सह तत्र महासुरः कोटिकोटिसहस्रैस्तु रथानाम् दन्तिनाम् तथा हयानाम् च वृतो युद्धे तत्रा बभून् महिषासुरः
तोम्रैर्भिन्दीपालैश्च शक्तिभिर्मूसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्ग प्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लील्यै प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरशिर्भिः मुमोच्चासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धुत्सटो देव्या वाहनकेशरी चचारासुरसैन्येषु वनेष्विहुताशनः निःश्वासान् मुमुच्चे यांश्च युद्धमानारण्यम्बिकः ता एव सद्या सम्भूता गणः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दीपालासपट्टिशैः नाशयन्तो असुरगणान् देवी शक्त्युपबृंहितः अवादयन्त पट्हान् गणः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान् महासुरान् पात्यामाश्चैवान्यान् घण्टास्वन् विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरम् मुसलेन भृशम् हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तरः क्षरौघेन कृताः केचिदरणाज्रे शयेनानुकारिणः प्राणान् मुमुच्चुस्त्रीदशार्दनः केषाञ्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारितः विच्छिन्नजङ्घास्त्वपरे पेतुरव्याम् महासुरः एकवावक्षिचरणः केचिद्देव्या द्विधा कृतः छिन्नेऽपि चान्ये शिरसि पतितः पुनरुत्थितः कबन्धा युयुधुर्देव्या गृहीत परमायुधः न नृतुश्चापरे तत्र युद्धे तुरील्याश्रिता कबन्धाश्छिन्नशीर्षा खड्गशक्तिवृष्टिपाण्याः तिष्ठति भाषन्तो देवी मन्ये महासुरः पातितैरथनागाश्वैर्सुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत स्महारणः शोणितौधा महानद्या सद्यस्तत्र प्रसुश्रुभु मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यम् असुराणाम् तथाम्बिका निन्येक्षयम् तथा वह्निस्तृणदारुमहाचयम् सा च सिंहो महानादम् उत्सृजन् धुत्केशरः शरीरेभ्यो मरारेणामसूनिव विचन्वति देव्या गणैश्च तैस्तत्र कृतम् युद्धम् महासुरैः यथैषाम् तुतुषुर्देवः पुष्पवृष्टिमुचो दिवि ओम् इति श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुर सैन्यवधो नाम द्वितीयो अध्यायः। ओम नमश्चण्डिकायै। अथ तृतीयोऽध्यायः। अथ ध्यानम्। ओम उदयद्भानुसहस्रकान्तिम् अरुणक्षौमाम् शिरोमालिकाम् रक्तालिप्तपयोधराम् जपवटीम् विद्यामभीतिम् वरम् हस्ताब्जैर्धतीम् त्रिनेत्र विलसद्वक्त्रारविन्दश्रियम् देवीं वध्यमाशुरत्मुक्ताम् वन्दे अरविन्दस्थिताम्। ओम ऋषिरुवाच निहन्यमानम् तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चुक्षरः कोपाद्ययो योधमथाम्बिकाम् स देवी शर्वर्षेण बवर्ष समरे असुरः यथा मेरुगृहे श्रृङ्गम् तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लील्यैव शरोत्करान् जघान् तुर्गान् बाणैर्यन्तारम् चैव वाजिनाम् चिच्छेच्च धुना सद्यो ध्वजम् तात्समुच्छ्रितम् बिभ्याच्चैत्रगात्रेषु छिन्धन्वानुमाशुगैः सच्छिन्धन्वा हताश्चो हत्सारथिः अभ्यधावत्ताम् देवी खड्गचर्मधरोऽसुरा सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान् भुजे सव्ये
देवीमप्यतिवेगवान् तस्याः खड्गो भुजम् प्राप्य पफाल नृपनन्दन ततो जग्राह शूलम् स कोपादरुणलोचनः विक्षेप्य ततस्तत्तु भद्रकाल्याम् महासुरः जाज्वल्यमानम् तेजोभिः रविबिम्बम् इमाम्बरात् दृष्ट्वा तदापच्छूलम् देवी झूलम् अमुञ्चत् तच्छूलम् श्रद्धा तेन नीतम् स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चाम्र स्त्री दशार्दनः सोऽपि शक्तिम् ममोचात् देव्यास्ताम्बिकादुतम् हुङ्काराभ्यताम् भूमौ पातयामास निष्प्रभाम् भग्नाम् शक्तिम् निपतिताम् दृष्ट्वा क्रोधसमन्वितः चिक्षेप चाम्रः शूलम् बाणैस्तदपि साच्छिन्नत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः वायुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारणः युद्धयामानो ततौ स्तुतु तस्मान्नागान् महीगतौ युयुधाते अति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारेण करप्रहारेण शिरश्चाम्रस्य पृथक्कृतम् उदग्रश्च रणे देव्यः शिलावृक्षाद् विरहितः दन्तमुष्टिस्थलश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोधतम् बाष्कलम् भिण्डीपालेन बाणैस्ताम्रम् तथान्धकम् उग्रास्समुग्रवीरम् च तथैव च महाहनुम् त्रिनेत्राज त्रिशूलेन जघान परमेश्वरी बिडालस्यास्यनाकायात् पातयामास वैशिरः दुर्धरम् दुर्मुखम् चौभौ शरैर्निन्ये यमक्षयम् एवम् संक्षीयमाणे तु स्वसैन्ये महिषासुरा माहिषेण स्वरूपेण त्रास्यामास्तान् गणान् कांशिचत्तुण्ड प्रहारेण खुरक्षेपैस्तथापरान् लाङ्गूलताण्डितांश्चान्यात् शृङ्गाभ्याम् च विदारितान् वेगेन कांश्चित्परान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकम् अभ्यधावत् सोऽसुरः सिंहम् हन्तुम् महादेव्याः कोपम् चक्रे ततोऽम्बिकः सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्याम् पर्वतान्चाञ्चिक्षेण च ननाद च वेगभ्रमण विक्षुण्णा मही तस्य वशीर्यत् लाङ्गूलेनाहतश्चाभि प्लावयामास सर्वतः धुत्शृङ्गभिन्नाश्च खण्डम् खण्डम् युयुर्धनः श्वासानिलास्तः शत्सो निपेतुर्नभसो अचलः इति क्रोधसमाधमात् मापतन्तम् महासुरम् दृष्ट्वा सा चण्डिका कोपम् तद्वधाय तदाकरोत् साक्षिपित्वा तस्य वै पाशम् तम्बमन्द महासुरम् तत्याज्माहिषम् रूपम् स्वपि बद्धो महामृधे तथा सिंहो अभवत् सद्यो यावत् तस्याम्बिका शिरः छिन्नति तावत् पुरुषा खड्गपाणिर्दर्शयत् तत् एवाशु पुरुषम् देवी चिच्छेदसायकैः तम् खड्गचर्मणा सार्धम् तथा सो अनुभून् महागजः करेण च महासिंहम् तम् च कर्षजगर्ज च कर्षतस्तु करम् देवी खड्गेन निर्कृन्तत् ततो महासुरो भूयो माहिषम् वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यम् सचराचरम् ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोधतः विषाणाभ्याम् च चिक्षेप चण्डिकाम् प्रति भूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तम् मधोद्धूत मुखरागाकुलाक्षरम् देव्योवाच गरज गरज क्षणम् मूढ मधु यावत् पिबाम्यहम् मया त्वयि हते यत्रैव गर्जिष्यन्त्याशु देवता ऋषिरुवाच हे मुक्त्वा समुत्पत्य सा अरूढा तु महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैन्मताडयत् ततः सोऽपि पदा आक्रान् तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीद् देवया वीर्येण संवृतः अर्धनिष्क्रान्तेवासौ युद्धमानो महासुरा
तया महासिना देव्या शिरिच्छित्वा निपातितः ततो हा कृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जगसुः सकला देवतागणः तुष्टुवुस्तां सुरां देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपत्यो नन्दितुश्चाप्सरो गणः। इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। ओम नमश्चण्डिकायै। अथ चतुर्थोऽध्यायः। अथ ध्यानम्। ओम कालाभ्राभां कटाक्षैररिकुलभेदां मौलिबद्धेन्दुरेखाम् शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्भन्ति त्रिनेत्राम् सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ओम ऋषिरुवाच शक्राद्यः सुरगुणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्यः तां तुष्टुवुः प्रणति निमृशरोधरान् सा वागभिः प्रहर्ष पुलकोद्गम चारुदेहः देव्या यया तत्मिदं जगदात्मशक्त्या निःशेष देवगण शक्ति समूहमूर्त्या ताम्बिकामखिल देव महर्षि पूज्यां भक्त्या नतः सं विदधातु शुभानि सानः यस्याः प्रभावम् अतुलम् भगवानन्तो ब्रह्मा हरश्च नाहि वक्तुमलं बलं च सा चण्डिका अखिल जगत् परिपालनाय नाशाय चाशुभयस्य मतिं करोतु। या श्री स्वयं सुकृतिना भवनेषु लक्ष्मीः पापात्मना कृद्ध्यां हृदयेषु बुद्धिः श्रद्धा सतां कुल जनप्रभवस्य लज्जां तां त्वां नता सम्परिपालय देवी विश्वम्। किं वर्ण्यां तव रूपमचिन्तमेतत् किं चाति वीरमसुरक्षयकारि भूरि किं चाहवेषु चरितानि त्वाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतु समस्त जगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिर्व्यापारः सर्वाश्रयाखिलमिदं जगदंश भूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्यः यस्याः समस्त सुरता समुदीर्णेन तृप्तिं प्याति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्ति हेतुरुच्चार्यसे त्वमत्येव जनैः स्वधाश या मुक्ति हेतुर्विचिन्त्य महाव्रता त्वम् अभ्यसे सुनियतेन्द्रिय तत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्जुषां निधानम् उद्गीत रम्यपाद पाठपतां च साम्नाम् देवी त्रयी भगवती भवभावनाये वारत्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिल शास्त्र सारा दुर्गासि दुर्भवसागर नौरसंगः श्रीः कैटभारि हृदय कृताधिवासा गौरी त्वमेव शशि मौलिकृत प्रतिष्ठा ईशत् सहासं मलं परिपूर्ण चंद्रा बिंबानुकारी कनकोत्तम कांति कांतम अत्यद्भुतम प्रहृत मातुरुषा तथापि वक्त्रम विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुप्तम भ्रकुटी करालम उद्यच्छशांक सदृश छवि सद्यः प्राणान् मुमोच महिषस्तदैव चित्रम कैर्जीव्यते हि कुप्तान्ताक्तर्शनेन देवी प्रसीद परमा भवती भवाये सद्यो विनाशयसि कोवती कुलानि विज्ञातमेतद्धुनैव यदस्तमेदन् अनीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसिना च सीदति धर्मवर्गः धन्यास्तेव निभृतात्मजभृत्यदारा येषां सदा अभ्युदयदा भवति प्रसन्ना धर्म्याणि देवी सकलानि सदैव कर्माणि यत्यादृता प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवी तेन दुर्गे स्मृता हर्षि भीतिमशेष जन्तोः सुस्तैः स्मिता मतिमतीव शुभान् ददासि दारिद्र्य दुख भय हारिणी कातुदन्या सर्वोपकार करणाय सदा अर्द्रचित्तः एविर्हितैर्जगदुपैति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पापम् संग्राम मृत्युम् अधिगम्य दिव्यम् प्रयान्तु मत्वेति नून महितान् विनहंसि देवी
दृष्ट्वैव किन्न भवति प्रकृति भस्म सर्वासुरान्रेषु यत् प्रहृणोषि शस्त्रम् लोकान् प्रयान्तु रिपुवपि शस्त्रपूता इत्थम् सतिर्भवति तेष्वपि तेत्साध्भिः खड्ग प्रभानिक्र विस्फोरणैस्तथोग्रैः शूलाग्रकान्ति निवहेन्द्रिशोऽसुराणाम् यन्नागताम् विलयमंशुम् मदिन्दुखण्डम् योग्याननम् तद्विलोकयताम् तदेतत् दुर्वृत्त वृत्शमनम् तव देवी शीलम् रूपम् तथैव चिन्त्यमतुल्यमन्यैः वीर्यम् च हन्त्री हृदेव प्राक्रमाणाम् वैरिष्वपि प्रकृतैव दया त्वेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपम् च शत्रुभय कारित्यहारि कुत्र चित्ते कृपा समनिष्ठा त्रिदृष्टा तयैव देवी वर्धे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलम् रिपुनाशनेन त्रातम् त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवम् रिपुगुणाभयमप्यास्तम् अस्माकम् उन्मत्सुरारिभवम् नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापज्ञाने स्वनेन च प्राच्याम् रक्ष प्रतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्याम् तथेश्वरि सौम्यानाम् यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थ घोराणि तै रक्षांस्मास्तथा भुवम् खड्गशूल गदादीनि यानि चास्त्राणि ते अम्बिके करपल्लव संगीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुता स्वैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगताम् धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैः स्त्रीदिशैर्दिव्यैः धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्योवाच ब्रियताम् तदशा सर्वे यदस्मोत्तो अभिवाञ्छितम् देवाऊचुः भगवत्या कृतम् सर्वम् न किञ्चिदवशिष्यते यद्यम् निहतः शत्रुस्माकम् महिषासुरः यदि चापम् वरो देयस्त्वयास्मकम् महेश्वरि संस्मृता त्वम् नो हिंसेथा परमापदः यश्च मृत्यः स्त्वैवेर्भिस्त्वाम् स्तोष्यत्तमलानने तस्य वित्यर्धविभवैर्धनदारादिसम्पदाम् वृद्धे अस्मत्प्रसन्नाम् त्वम् भवेथा सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतो अर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली भुवान् तर्हिता नृप इत्येतत् कथितम् भूप सम्भूता स यथा पुरा देवी देव शरीरेभ्यो जगत्त्रयहितैषिणीः पुण्यश्च गौरी देहात्सा समुद्भूता यथाभवत् बधाय दुष्टदैत्यानाम् तथा शुम्भ निशुम्भयोः रक्षणाय च लोकानाम् देवानामुपकारिणि तच्छृणुष्व महाख्यातम् यथावत् कथयामि ते ह्रीम् ओम् इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थो अध्यायः। ओम नमश्चण्डिकायै। अथ पंचमो अध्यायः विनियोगः। ओम अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवतः अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजम् सूर्यस्तत्त्वम् सामवेदः स्वरूपम् महासरस्वती प्रीति अर्थे उत्तरचरित्र पाठे विनियोगः। अथ ध्यानम्। ओम घंटा शूलहलानि शंखमुसले चक्रम् धनुसायकम् हस्ताब्जैर्धतीम् धनान्तविलसच्छीम् तांशुतुल्यप्रभावम् गौरी देशमुद्भवाम् त्रिजगतामाधारभूताम् महा पूर्वामत्र सरस्वतीमनुभजे शुभादिदैत्यार्दिनी। ओम कलीम्। ऋषिरुवाच पुरा शुम्भ निशुम्भाभ्याम् सुराभ्याम् शचीपतेः त्रैलोक्यम् यज्ञभागाश्च हृता मद्बलाश्रयात् तावेव सूर्यताम् तद्वद् अधिकारम् तथैवरम् कौबेर्मथ्याम्यम् च चक्राते वरुणस्य च तावेव पवनर्धिम् च चक्रतुर्वहिनी कर्म च ततो देवा विनिर्धूता भ्रष्टराज्यः पराजितः हृताधिकारस्त्री दशास्ताभ्याम् सर्वे निराकृतः महासुराभ्याम् ताम् देवीम् संसमृत्य पराजिताम् त्यासमाकम् वरो दत्तो
यथा अपत्सु स्मृताखिलः भवताम् नाश्यष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिर्देव हिमवन्तम् नगेश्वरम् जग्मुस्तत्र ततो देवीम् विष्णुमायाम् प्रतुष्टुः देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतः समताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्रूपिण्यै सुखायै सततम् नमः कल्याण्यै प्रणताम् वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृताम् लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतने विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानाम् चाखिलेषु या भूतेषु सत्तम् तस्यै व्याप्तिदेव्यै नमो नमः चित्तरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः
शुभ हेतुरी श्री शुभानि भद्राणभिहन्तु चाप्दः या साम्प्रतम् चोधत् दैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तदक्षणमेव हन्ति नः सर्वापदो भक्तिविनिम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानाम् देवानाम् तत्र पार्वती स्नातुमभ्याययौ तोये जाह्नव्या नृपनन्दन साब्रवीतान् सुरान् शुभ्रूर्भवदिभिः स्तुवते यत्र कः शरीरकोशतश्चास्यः समुद्भूता ब्रवीच्यवः स्तोत्रम् ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिकाः कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्याम् विनिर्गतायाम् तु कृष्णा भूत्सापि पार्वती कालकेति समाख्याता हिमाचल कृताश्रयाः ततो अम्बिकाम् परम् रूपम् बिभ्राणाम् सुमनोहरम् ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयौ ताभ्याम् शुम्भाय चाख्याता अतीव सुमनोहराः काप्यास्ते स्त्री महाराज भास्यन्ती हिमाचलम् नैव तादृक् क्वचिद्रूपम् दृष्टम् केनचिदुत्तमम् जायताम् काप्यसौ देवी गृह्यताम् चासुरेश्वर स्त्रीरत्नमति चारवङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र ताम् भवान् दृष्टुमर्हति यानि रत्नानि मणियो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतम् भान्ति ते गृहे। ऐरावतः समानीतो गजरत्नम् पुरन्दरात् पारिजाततरुश्चायम् तथैवोच्चैश्रवाहया विमानम् हंससंयुक्तम् एतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतम् यदासीद्वेधसोऽद्भुतम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीम् ददौ चाब्धिर्मालाम् मलानपङ्कजाम् छत्रम् ते वारुणम् गेहे काञ्चन श्रावी तिष्ठति तथायम् स्यन्दनवरो यः पुरा असीत् प्रजापतेः मृत्योरुत्क्रान्तिदानाम् शक्तिरीस्त्वया हृतः पाशः सलिराजस्य भ्रातुस्त्व परिग्रहे निशुम्भस्याभिजातश्च समस्ता रत्नजात्याः वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवम् दैत्येन्द्र रत्नानि समस्तान्यहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवम् दूतम् देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनानमम् यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु सा तत्र गत्वा यत्रास्ते शैलो देशे अतिशोभिने सा देवी ताम् ततः प्राह सलक्षणम् मधुरया गिरा दूतोवाच देवी दैत्येश्वरः शुम्भस् त्रैलोके परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागता अव्याहताज्ञाः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारिः स यदः शृणुष्व तत् मम त्रैलोक्यमखिलम् मम देवावशानुगः यज्ञभागानहम् सर्वानुपाशनामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषितः तथैव गजरत्नम् च कृत्वा देवेन्द्रवाहनम् क्षीरोद्मथनोद्भूतम् अश्वरत्नम् ममामरैः उच्चैः श्रवस् संज्ञम् तत् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु ऋगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूताम् त्वाम् देवी लोके मन्यामहे वयम्
सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरु विक्रमम् भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यम् अतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्धया समालोच्य मत्परिग्रहताम् व्रज। ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रा ययेदम् धार्यते जगत्। देव्योवाच सत्यमुक्तम् त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामलबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरा मां जित्वा किच्रेणात्र पाणिं गृह्णातु मे लघु। दूतवाच अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाग्रतः त्रैलोके कः पुमांस्तिष्ठ्यग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सन्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्यः सकला देवास्तस्थुर्येषां न संयुगे शुम्भादीनां कथां तेषां स्त्री प्रास्यसि सन्मुखम् सा त्वं गच्छ म्यैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि। देव्योवाच एवमेतत् बली शुम्भो निशुम्भश्चाति वीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सा त्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः तदा चक्षाव सुरेन्द्राय स च युक्तं करोतु तत्। ओम इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये देव्या दूत संवादो नाम पंचमो अध्यायः। ओम नमश्चण्डिकायै। अथ षष्ठोऽध्यायः। अथ ध्यानम्। ओम नागाधीश्वरविष्टराम् फणिफणोत्तम सौररत्नावली भास्वद्देहलताम् दिवाकरनिभाम् नेत्रत्रयोद्भासिताम् माला कुंभ कपाल नीरजकराम् चन्द्रार्धचूडाम् पराम् सर्वज्ञेश्वर भैरवाङ्कनील्याम् पद्मावतीम् चिन्तये। ओम ऋषिरुवाच इत्याक्रण्य वचो देव्या सदूतो अमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुरार्ततः सक्रोधः प्राह दैत्यानामधिपम् धूम्रलोचनम् हे धूम्रलोचनाशु त्वं स्वै सैन्यपरिवारितः तामानय बलाद्दुष्टाम् केशाकर्षण वेहबलाम् तत्परित्राणदः कश्चित् यदि वोत्तिष्ठते अपरः साहन्तव्यो अमरो वापि यक्षो गन्धर्व एव वः। ऋषिरुवाच तेनाज्ञप्त सततः शीघ्रम् स दैत्यो धूम्रलोचनः वृत्तः षष्ट्या सहस्राणाम् असुराणाम् द्रुतम् ययौ सा दृष्ट्वा ताम् ततो देवीम् तुहनाचल संस्थिताम् जगादोच्चैः प्रायहीति मूलम् शुम्भ निशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्याम्येष केशाकर्षण विह्वलाम्। देव्योवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्येषि मामेवम् तथा किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सो अभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तम् भस्म सा चकाराम्बिका ततः अथ क्रुद्धम् महासैन्यमसुराणाम् तथाम्बिकः बवर्ष सायकैस्तीक्ष्णैस्तथा शक्ति प्रश्वधैः
ततोऽधुत्सटः कोपात् कृत्वा नादम् सुभैरवम् पपातासुरसेनायाम् सिंहो देव्या स्ववाहनः कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् सजघान् महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तल्प्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहु शिरसः कृतास्तेन तथा परे पपौ च रुधिरम् कोष्ठादन्येषाम् धुत्केसरा क्षणेन तद्बलम् सर्वम् क्षयम् नीति महात्मनः तेन केसरीणाम् देव्या वाहनेनातिकोऽपि न श्रुत्वा तम् सुरम् देव्या निहितम् धूम्रलोचनम् बलम् च क्षयितम् कृत्सनम् देवी केसरिणा ततः चुकोप दैत्याधिपतिः शुम्भा प्रस्फुरिताधरः आज्ञापयामाश्च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत् गत्वा च ससामान्यताम् लघुः केशेष्वाकृष्यवद्भाव यदि वः संशयो युधि तदा शेषायुधैः सर्वैर्सुरैर्विनिहन्यताम् तस्याम् हतायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रम् आगम्यताम् बद्ध्वा गृहीत्वा तामथाम्बिकाम् ओम् इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भ निशुम्भ सेनानि धूम्रलोचन वधो नाम षष्ठोऽध्यायः। ओम नमश्चण्डिकायै। अथ सप्तमोऽध्यायः। अथ ध्यानम्। ओम ध्यायेयम् रत्नपीठे शुककल्पठितम् शृण्वतीम् श्यामलाङ्गीम् न्ययिस्ताङ्घ्रीम् सरोजे शशिशकलधराम् वल्लकीम् वादयन्तीम् काल्हाराबद्धमालाम् नियमितविलसच्चोलिकाम् रक्तवस्तराम् मातङ्गीम् शङ्खपात्राम् मधुरमधुमदाम् चित्रकोद्भासि भालाम्। ओम ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमः चतुरङ्गबलोपेता यूयुरभ्युदयतायुधा दद्रशुस्ते ततो देवीम् ईषद्भासाम् व्यवस्थिताम् सिंहस्योपरि शैलेन्द्र शृङ्गे महती काञ्चने ते दृष्ट्वा ताम् समादातमुद्यमम् चक्ररुद्यतः आकृष्य चापासि धरास्तथान्ये तत्समीपगः ततः कोपम् चकारोच्चैरम्बिका तानरीम् प्रति कोपेन चास्यावदनम् मशीवर्णम् अभूत्तदा भ्रकुटीकुटिलात्तस्या ललाटफलकाद्युतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणः द्विपीच्चरम् परिधाना शुष्कमासाति भैरवा अतिविस्तारवदना जिह्वाललन् भीषणः निमग्ना रक्तनयना नानापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् अभ्यक्षत तद्बलम् पाश्रीग्रहणाङ्कुश ग्राह्योद्घण्टासमन्वितान् समादायैघस्तेन मुखे चिक्षेपवारणान् तथैव योधम् तुर्गै रथम् सारथिनाम् सह निक्षिप्य वक्त्रे दशनैश्चर्व्यन्त्यतिभैरवम् एकम् जग्राह केशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि सशस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह रुषा दशनैर्मथितान्यपि बलिनाम् तद्बलम् सर्वम् असुराणाम् दुरात्मनाम् ममर्दा भक्षच्चान्यैन् अन्याश्चातैडे तथा असिना निहतः केचित् खट्वाङ्गताडितः जगम् उर्विनाशमसुरा दन्ताग्राः विहतास्तथा क्षणेन तद्बलम् सर्वम् असुराणाम् निपातितम् दृष्ट्वा चण्डो अभिद्रुद्राव ताम् कालीमतिभीषणाम् शर्वर्षैर्महाभीमैर्भीमाक्षीम् ताम् महासुरा छादयामाश्चक्रैश्मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्येकानि विस्मानानि तन्मुखम् बभ्रु यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमम् भैरवनादिनी काली करालवक्त्रान्त्र दुर्दर्श दशनोज्ज्वला
उत्थाय च महांसीतहम् देवी चण्डमधावत् गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डो अभ्यधावत्ताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपादत् भूमौ सा खड्गाभिहतम् रुषा हतशेषम् ततः सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डम् च सुमहावीर्यम् दिशो भेजे भयातुरम् शिरश्चण्डस्य काले च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहास मिश्रमभेत्य चण्डिकाम् मया त्वात्रौ प्रहितो चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भम् निशुम्भम् च हनिष्यसि ऋषिरुवाच तावानीतौ ततौ दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीम् कल्याणी ललितम् चण्डिकावचः यस्माच्चण्डम् च मुण्डम् च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। ओम इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये चण्डमुण्डवधो नाम 7मो अध्याय। ओम नमश्चण्डिकायै। अथ 8मोऽध्याय। अथ ध्यानम्। ओम अरुणाम् करुणावतारङ्गिताङ्क्षी धित्पाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृताम् मयूखैरमहित्येव विभावये भवानी। ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोऽप्राधीन चेत्तः शुम्भा प्रतापवान् उद्योगम् सर्वसैन्यानाम् दैत्यानामादिदेशसः अद्य सर्वबलैर्दैत्यः खड्गशीतरुदायुधा कम्बूनाम् चतुर्शीतिर्निर्यान्तु स्वबलैर्वृतः कोटिवीर्याणि 50 असुराणाम् कुलानि वै 100 कुलानि धौम्राणाम् निर्गच्छन्तु ममाज्ञाः कालका दौर्हृदा भौर्या कालके यास्तथासुरः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरितामम् इत्याज्ञाप्य स्वरपतिः शुम्भो भैरवशासनः निर्जगाम् महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूर्यामास धरणी गगनान्तरम् ततः सिंहो महानादम् अतीव कृत्वान् नृप घण्टास्वनेन तन्नादम् अम्बिका चोबृहन्यत् धनुर्जा सिंहघण्टानाम् नादापूर्तिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानन तम् निनादम् उपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरदुषाम् भवायामृसिंहानामतिवीर्यबलान्वितः ब्रह्मेश गोविष्णूनाम् तथेन्द्रस्य च शक्त्याः श्रीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाम् ययुः यस्य देवस्य यद्रूपम् यथा भूषणवाहनम् तद्वद्देव हि तच्छक्ति सुरान् योधुमाययो हंसयुक्त विमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणा शक्तिर्ब्रह्माणी सा विधीयते माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योधुमभयाययो दैत्यानम्बिका गुरुरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशारङ् खड्गहस्ताभ्युपाययो यज्ञवाराहमतलम् रूपम् या बिभ्रतो हरेः शक्ति साप्ययाययो तत्र वाराहीम् बिभ्रती तनुम् नारसिंहीम् नरसिंहस्य बिभ्रती सदृशम् वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्र संहतिः वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा तथा परिवृतिस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुरः शीघ्रम् मम प्रीत्या अह चण्डिकाम् ततो देवी श्रीरातु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा च धूम्रजटिलम्
ईशानमपराजितः दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवः सन्तु हविर्भुजः यूयम् प्रयात् पातालम् यदि जीवितुमिच्छत् बलाबले पादच्चेद भवन्तो युद्धकाङ्क्षिणः तदा गच्छत् तृप्त्यन्तु मच्छिवः प्रेषितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवा स्वयं शिवदूतीति लोकेऽस्मिन् स्ततः साख्यातिमागतः ते अपि श्रुत्वा वचो देव्या शर्वाख्यतम् महासुरः अमर्षा पूरिता जग्मुर् यत्र कात्यायनी स्थितः तथा प्रथममेवाग्रे शरशक्तिरिष्टिवृष्टिभिः बवर्षरुद्धतामर्षास्ताम् देवीममरारयः सा च तान् प्रहितान् बाणाच्छूलशक्ति प्रश्वधान् चिच्छेद लीलायद्धमात् धनुर्मुक्तैर्महेषुभिः तस्याग्रस्तथा काली शूलपाता विदारितान् खट्वाङ्गयोथितांश्चरीन् कुर्वती व्यच्चरत्तदा कमण्डलू जलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाक्रोच्छत्रून् येन येन समधावतिः माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जङ्घान् कौमारी तथा शक्त्यातिकोपन ऐन्द्रिकुलस्पातेन शतशो दैत्यदानवः पेतुर्विदारतः पृथिव्याम् रुधिरौघ प्रवर्षिणः तुण्डप्रहार विध्वस्ता दंष्टाग्रक्षतवक्षसः वाराहमूर्त्या न्यपन्तश्चक्रेण च विदारितः नखैर्विदातांश्चन्यान् भक्ष्यन्ति महासुरान् नारसिंही चचाराजौ ननादपूर्ण दिगम्बरः चण्डाट्टहासैर्सुरः शिवदूत्यविदूषितः पेतुः पृथिव्याम् पतितांश्तांश्चखादात्तासदः इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दिष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकः पलायन् परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योधुमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत यस्य श्रीरितः समुत्पतति मेदिन्याम् तत्प्रमाणस्तदासुरः युयुधे सा गदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलशे नास्तस्याशु बहुशुस्रावशोणितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमः यावन्ता पतितास्तस्य श्रीरारक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवः समम् मातृभिर्यत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बवाह रक्तम् पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनम् चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतम् सुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुद्धिस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः शक्त्या जगान् कौमारी वाराही च तथासिनः माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् सा चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपात्योभयरक्तौघ स्तेनासञ्छत्सो असुरः तैश्चासुरसिक्सम्भूतैर्सुरैः सकलम् जगत् व्याप्तमासीत् ततो देवा भयमाजमुरुत्तमम् तान् विशृणन्नान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीम् चामुण्डे विस्तीर्णवदनम् कुरु मच्छस्त्रपात् सम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वम् वक्त्रेणानेन वेगिना भक्ष्यन्ति चररणे तदुपन्नान् महासुरान् एवमेष क्षयम् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पतस्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजघान्तम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो असावजघानात् गदया तत्र चण्डिकाम् नाचास्या वेदनाम् चक्रे गदापातो अल्पिकामपि तस्याः तस्य देहात्तु बहुसस्रावशोणितम् यतस्ततस्वक्त्रेण चामुण्डा सम्प्रीतच्छति मुखे समुद्गता तेऽस्या रक्तपातान् महासुरः
ताश्चखादात् चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्ष्टिभिः जघान रक्तबीजम् तम् चामुण्डा पीति शोणितम् स पपात् महीपृष्ठे शस्त्रसंग समाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षम् अतुलम् अवापुस्त्रिदशा नृप तेषाम् मातृगणो जातो ननर्ता श्रृङ्गमदो दधाः। ओम् इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये रक्तबीजवधो नाम 8मो अध्यायः। ओम नमश्चण्डिकायै। अथ 9मोऽध्यायः। अथ ध्यानम्। ओम बन्धूकाञ्चन्यभम् रुचिराक्षमालाम् पाशाङ्कशौचवर्दाम् निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणम् त्रिनेत्रमर्धाम्बिकेशमनिशम् वपुराक्ष्यामि। ओम राजा उवाच विचित्रमिदमाख्यातम् भगवन् भवतामहम् देव्याश्चैत्रमाहात्म्यम् रक्तबीज वधाश्रितम् भूयश्चेच्छाम्यहम् श्रोतुम् रक्तबीजे निपातिते चकार शुम्भो यत्करम् निशुम्भश्चातिकोपनः। ऋषिरुवाच चकारकोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हत्येषन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोऽत मुख्यया सुरसेनया तस्याग्रस्तस्तथा पृष्ठे पार्श्वोश्च महासुरः सन्दष्टौ स्फुटा क्रुद्धा हन्तु देवीमुपायौ आजगाम् महावीर्यः शुम्भोऽपि सुबलैर्वितः निहन्तु चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शर्वर्षम् अतीवोग्रम् मेघयोरिव वर्षतौ चिच्छेदास्ताच्छास्ताभ्याम् चण्डिका स्वश्रोत्क्रैः ताडयामाश्चाङ्गेषु शस्त्रौघर्सुरेश्वरौ निशुम्भो निशितम् खड्गम् चर्मचादाय सुप्रभम् अताड्यन्मूर्धनि सिंहम् देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेद चर्मचाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेप सोऽसुरः तामपश्यद्विधा चक्रे चक्रेणाभिमुखागताम् कोपाधमातो निशुम्भोऽत शूलम् जग्राह दानवः आयातम् मुष्टिपातेन देवी तच्चापि चूर्ण्यत् आविद्याथ गदाम् सोऽपि चिक्षेप चण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागतः तथा परशुहस्तम् तमायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणौघैर्पातयत भूतले तस्मिन् निपतते भूमौ निशुम्भे भीम विक्रमे भ्रातरयतीव संक्रुद्धा प्रयौ हन्तुमम्बिकाम् सारथस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिर्तुल्यैर्व्याप्य शेषाम् भवौ नभः तमायन्तम् समालोक्य देवी शङ्खमवादयत् जया शब्दम् चापि धनुश्चकारातीव दुस्सहम् पूरयामास कुकुभो निजघण्टा स्वनेन च समस्तदैत्यसैन्यानाम् तेजोवधविदायिना ततः सिंहो महानादैस्त्याजिते भमहामदैः पूरयामास गगनम् गाम् तथैव दिशो दश ततः काले समुत्पत्य गगनम् क्षमामताडयत् कराभ्याम् तन्निनादेन प्राक्ष्वनास्ते तिरोहता अट्टाट्टहासम् शिवम् शिवदूती चकारः तैः शब्दैः सुरास्त्रेषु शुम्भः कोपम् परम् ययौ दुरात्मंस्तिष्ठ तिष्ठेति व्याजहाराम्बिका यदा तदा जेत्तभिहितम् देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणः आयान्ति बहिनर्कूटाभा सा नृस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयन्तरम् निर्घात् निःस्वनो घोरो जितवान् वनीपते शुम्भमुक्ताच्छरान् देवीम् शुम्भस्तत्प्रहिताच्छरान् चिच्छेद स्वश्रैरुग्रैः शतशोऽथ सहस्रशः तथा सा चण्डिका क्रुद्धा शूलेनाभिजघान्तम् सा तदा विहितो भूमौ मूर्छितो निपपातः
ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघान शरैर्देवीम् कालीम् केसरणीम् तथा पुनस्कृत्वा बाहूनाम् आयुतम् धनुजेश्वरः चक्र आयुधेन दितिजच्छादयामाश्चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चिच्छेद तानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत् वै हन्तुम् दैत्यसेनाम् समावृतः तस्यापतत् एवाशु गदाम् चिच्छेद चण्डिका खड्गेन सिद्धारेण स च शूलम् समाददे शूलहस्तम् समायन्तम् निशुम्भ ममरार्दनम् हृदि विव्याध शूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृद्यान्निः श्रितोऽपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनुवत्ततः शिरिश्चिच्छेद खड्गेन ततो असावत् तद्भुवि तथा सिंहश्चखादोग्रम् दंष्टुक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्ति निर्भिन्नः केचिन्नेषुर्महासुरः ब्रह्माणि मन्त्रपूतेन तोयनान्येन निराकृतः माहेश्वरी त्रिशूलेन भिन्नः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्या दानवः कृतः वज्रेण चेन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुरः केचिन्नष्टः महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ओम् इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये निशुम्भवधो नाम नवमो अध्यायः। ॐ नमश्चण्डिकायै अथ दशमोऽध्यायः। अथ ध्यानम्। ॐ उत्तप्त हेमरुचिराम् रविचन्द्रवहनी नेत्राम् धनुषशरयुताङ्कुश पाशशूलम् रम्यैर्भुजैश्च दधतीम् शिवशक्तिरूपाम् कामेश्वरीम् हृदि भिजामि धृतेन्दुलेखाम्। ॐ ऋषिरुवाच निशुम्भम् निहतम् दृष्ट्वा भ्रात्रम् प्राणसंमितम् हन्यमानम् बलम् चैव शुम्भा क्रुद्धोऽब्रवीर्वचा बलावले पाद्दुष्टे त्वम् मा दुर्गे गर्भमावह अन्यासं बलमाश्रित्य युध्यसे याति मानिनि। देव्योवाच एकैवाहम् जगत् यत्र द्वितीय काममापरा पश्यैता दुष्टम्यैव विशन्त्यो मद्विभूत्याः तथा समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनो जग्मुर् एकैवासी तदाम्बिका। देव्योवाच अहम् विभूत्या बहुभिरः रूपैर्यदा स्थितः तम् संहृतम् यैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रवृत्ते युद्धम् देव्याः शुम्भस्य चोभयोः पश्यताम् सर्वदेवानाम् असुराणाम् च दारुणम् शर्वर्षैः जितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युग्मभूत् भूयः सर्वलोकभयङ्करम्। दिव्यान्स्त्राणि शत्सो मुमुचे यान्यथाम्बिका भवञ्जितानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरि बभञ्जलील्यैवोग्रोहो हुङ्कारोच्चारणादिभिः। तथा शर्षतैर्देवीम् आच्छादयत् सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदिचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथाददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्। तथा खड्गमुपादाय शतचन्द्रम् च भानुमत् अभ्यधावत् तदा देवीम् दैत्यानामधिपेश्वरः तस्यापतत् एवाशु खड्गम् चिच्छेद चण्डिकः धनुर्मुक्तैः शितैर्बाणैश्चरम् चार्ककरामलम् हताश्वः सा तदा दैत्यश्छिन्न धन्वा विसारथिः जग्राहमुद्गरम् घोरम् अम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरम् निश्चैश्रैः तथापि सो अभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान्। सा मुष्टिम् पातयामास हृदये दैत्यपुङ्गवः देव्यास्तम् चापि सा देवी तेलनोरसताडयात् तलप्रहाराभिहतो निपपात्महीतले
स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि स निराधारा युधे तेन चण्डिका नियुद्धं खे तदा दैत्य चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध मुनि विस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा नेतां विकासः उत्पात्य भ्रामयामास चिक्षेप धरणीतले साक्षिप्तो धरणीं प्राप्य मुष्टिं मुद्यम्य वेगितः अभ्यधावत् दुष्टात्मा चण्डिका निधिनेच्छया तमास्यान्तं ततो देवी सर्वदैत्यजनेश्वरम् जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सागतासुः पपातोरव्यां देवी शूलाग्रविक्षतः चालयन् सकलां पृथ्वीं सावधिद्वीपां सपर्वताम् ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थमतीवा निर्मलं चाभवन्नभः उत्पात मेघा सोलका ये प्रागा संस्ते शमं ययुः सरितो मार्गवाह्यंस्त तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्ष निर्भर मानसः बभूवुर्निहिते तस्मिन् गन्धर्वा ललितं जुगुः आवाद्यंस्तथैवान्यै नन्दितुश्चाप्सरोगणाः बभूव पुण्यास्तथा वार्ता सुप्रभो अभूव दिवाकरः जज्ज्वल्लुश्चागन्यः शान्तः शान्तः दिग्जनित्स्वनः ओम् इति श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भवधो नाम 10 अध्यायः। ओम नमश्चण्डिकायै अथ 11 अथ ध्यानम् ओम बालरविद्युतिम् इन्दुकिरीटाम् तुङ्गुकुचाम् नयनत्रययुक्ताम् समेरमुखी वरदाङ्कुशपाशाभीतिकराम् प्रभजे भुवनेशी। ओम ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्रः सुरा वह्निपुरोगमास्ताम् कात्यायनी तुष्टुवुरिष्टलाभाद् विकाशी वक्ता विकाशिताशः देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतो अखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वम् तमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका मही स्वरूपेण यतः स्थितासि अपां स्वरूपस्थितया त्वयैतत्ताप्यायते कृत्सनमलङ्घवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजम् परमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवी भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वय्येकया पूरितं व्यैतत् का ते स्तुतिः स्तव्यपरा परोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वां स्तुता स्तुतैका वा भवन्तु परमोक्तयाः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्यौ परतौ शक्ते नारायणी नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सृष्टिस्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते हंसयुक्त विमानस्थे ब्रह्माणी रूपधारिणी कौशंभा क्षरिके देवी नारायणी नमोस्तुते त्रिशूल चंद्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूर कुक्कुटवृते महाशक्तिधरे अनघे कौमारी रूप संस्थाने नारायणी नमोस्तुते शंख चक्र गदाशारंग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते गृहीतोग्र महाचक्रे दंष्ट्रो धृत वसुंधरे
वराहरूपिणी शिवे नारायणी नमोस्तुते। नृसिंहरूपेण उग्रेण हन्तुम् दैत्यान् कृतोद्यमे त्रैलोकत्राण सहिते नारायणी नमोस्तुते। किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणी नमोस्तुते। शिवदूती स्वरूपेण हतदैत्य महाबले घोररूपे महाराभे नारायणी नमोस्तुते। दंष्ट्राक्रालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणी नमोस्तुते। लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि स्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते। मेघे सरस्वती वरे भृत्ति बाभ्रवी तामसी नियते त्वं प्रसीदेशे नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भय भयस्त्राहिनो देवी दुर्गे देवी नमोस्तुते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमोस्तुते। ज्वालाक्रालमत्युग्रं शेषासूरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोस्तुते। हिनस्ति दैत्यतेजांसि स्वनेना पूरया जगत् सघण्टा पातु नो देवी पापेभ्यो अनाः असुरा श्रीवसा पङ्कचित्तस्ते करोज्ज्वलः शुभाय खड्गो भवतुः चण्डिके त्वां नता भयम्। रोगान् शेषान् अपहंसि तुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामिश्रितानां न विपन्नराणां त्वामिश्रिता ह्यश्रयतां प्रयान्ति। एतत् कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैर्नेकैर्बहुधा तमूर्तिं कृताम्बिके तत्प्रकृति कान्या। विद्यासु शास्त्रेषु विवेकदीपेष्वादेषु वाक्येषु चाकात्वदन्या मम त्वगर्तेति महान्धकारे बिभ्रामि यत्ते तदतीव विश्वम्। रक्षांसि यत्रोग्र विशाश्च नागा यत्तारयोदस्यो बलानि यत्र दावानलो यत्र तथाभिमध्ये तत्र स्थिता त्वं परिपासि विश्वम्। विश्वेश्वरी त्वं परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम्। विश्वेश वन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्ति नम्रः। देवी प्रसीद परिपालयनोर्भीतेर्नित्यं यथा सुरवधा दधुनैव सद्यः। पापानि सर्वजगतां प्रश्नं नयाशु उत्पात पाक जनतास् महोपसर्गान्। प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव। देव्योवाच वरदाहं सुरगणा वरं यन्मनसेच्छथ तं वृणुध्वं प्रयच्छामि जगतामुपकारकम्। देवाऊचुः सर्वावधा प्रशमनं त्रैलोकस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैर्विनाशनम्। देव्योवाच वैवस्वते यन्त्रे प्राप्ते 28 युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्यते महासुरौ। नन्दगोप गृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाश्ययिष्यामि विन्ध्याचल निवासिनी। पुनरप्यति रौद्रेण रूपेण पृथ्वीतले अवतीर्हनिष्यामि वैप्रचित्तांस्तु दानवान्। भक्ष्यन्ताश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमः। ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्यवहारिष्यन्ति सततं रक्तदन्तिकाम्। भूयश्च शतवार्षिक्याम् अनावृष्ट्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययोनिजा। ततः शतेन नेत्राणां निरीक्षिष्यामि यं मुनीन् कीर्तिष्यन्ति मनुजः शताक्षीमिति मा ततः। ततोऽहमखिलं लोकमात्मं देशमुद्भवैः भरिष्यामि सुरः शाकैरावृष्टैः प्राणधारकैः। शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरम्। दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले। रक्षांसि भविष्यामि मुनीनां त्राणकारणात् तदा मां मुनिः सर्वे स्तोष्यन्त्या नम्रमूर्त्या। भीमादेवीति विख्यातं
तन्मे नाम भविष्यति। यदारुणाख्यास्त्रैलोक्ये महाबाधां कृष्यति तदाहं भ्रामरं रूपं कृत्वा असंख्येष्टपदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम्। भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं कृष्याम्यरि संक्षयम्। ओम इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्याः स्तुतिर्नाम 11 अध्याय। ओम नमश्चण्डिकायै। अथ 12 अध्याय। अथ ध्यानम्। ओम विद्युद्दामः समप्रभाम् मृगपतिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवालखेटविलसद्धस्ताभिरासेविताम् हस्तैश्चक्रगदाशिखेट विशिखांश्चापम् गुणम् तर्जनीम् बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे। ओम देव्योवाच एभिः स्तवैश्च मां नित्यम् स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशिष्याम्यस्य संशयम्। मधुकैटभनाशं च महिषासुरघातनम् कीर्तिष्यन्ति ये तद्वद् वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैवे भक्त्या मम महात्म्यमुत्तमम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यम् न चैवेष्टवियोजनम्। शत्रुतो न भयम् तस्य दस्युतो वा न राजतः न शस्त्रान् लतो योधात् कदाचित् सम्भविष्यति। तस्मान् ममैतन्महात्म्यम् पठितव्यम् समाहितैः श्रोतव्यम् च सदा भक्त्या परम् स्वस्त्यैनं हि तत्। उपसर्गान् शेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातम् महात्म्यम् शमयेनमम्। यत्रैतत् पठ्यते सम्यक् नित्यमायतनेमम् सदा न तद्विमोक्ष्यामि साम्निध्यम् तत्र मे स्थितम्। बलिप्रदाने पूजायाम् अग्निकारे महोत्सवे सर्वम् ममैतच्चरितम् उच्चारिम् श्राव्यमेव च। जानता अजानता वापि बलिपूजाम् तथा कृताम् प्रीतच्छिष्याम्यहम् प्रीत्या वहनि होमम् तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् ममैतन्महात्म्यम् श्रुत्वा भक्ति समन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्महात्म्यम् तथा चोपपत्त्यः शुभः पराक्रमम् च युद्धेषु जायते निर्भय पुमा। रिपवः संख्यम् यान्ति कल्याणम् चोपपद्यते नन्दते च कुलम् पुंसाम् महात्म्यमम् शृण्वताम्। शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु महात्म्यम् शृणुयानमम्। उपसर्गः शमम् यान्ति ग्रहपीडाश्च दारुणः दुःस्वप्नम् च निर्भिर्दृष्टम् सुस्वप्नुपजायते। बालगृहाभिभूतानाम् बालानाम् शान्तिकारकम् सङ्घातभेदे च नृणाम् मैत्रीकरणमुत्तमम्। दुर्वृत्तानाम् शेषाणाम् बलहानिकरम् परम् रक्षोभूत्पिशाचानाम् पठनादेव नाशनम्। सर्वम् ममैतन्महात्म्यम् मम सन्निधिकारकम् पशुपुष्पार्धधूपैश्च गन्धदीपैस्तथोत्तमैः। विप्राणाम् भोजनैर्होमैः प्रोक्षणीयैर्हर्निशम् अन्यैर्विविधैर्भोगैः प्रदानैर्वत्सरेण्यः। प्रीतिर्मे क्रियते सास्मिन् सुकृत्सुचरिते श्रुते श्रुतम् हरति पापानि तथा आरोग्यम् प्रयच्छति। रक्षाम् करोति भूतेभ्यो जन्मनाम् कीर्तनम् मम युद्धेषु चरितम् यन्मे दुष्टदैत्यनिवर्हणम्। तस्मिन् श्रुते वैरीकृतम् भयम् पुंसाम् न जायते युष्माभिस्तुत्यो याश्च ब्रह्मऋषिभिः कृतः। ब्रह्मणा च कृतास्तास्तु पृच्छन्ति शुभाम् मतिम् अरण्ये प्रान्ते वापि दावाग्निपरिवारतः। दस्युभिर्वा वृतः शून्ये गृहीतो वापि शत्रुभिः
सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो बध्यो बन्धगतोऽपि वा आघूर्णितो वा पातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु संग्रामे भृशदारुणे सर्वबाधासु घोरासु वेधानाभ्यर्थितोऽपि वा समरणमैतच्चरितं नरो मुच्येत संकटात् मम प्रभातात् सिंहाद्या दस्यवो वैरिणस्तथा दूरादे प्लायन्ते समर्थश्चरितं मम। ऋषिरुवाच इत्युक्ता स भगवती चण्डिका चण्डविक्रमा पश्येतामेव देवानां तत्रैवान्तर्धीयत ते अपि देवा निरान्तका स्वाधिकारान् यथा पुरा यज्ञभागभुजा सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भो देवृपो युधि जगद्विध्वंसनि तस्मिन् महोग्रे अतुल विक्रमे निशुम्भेच महावीर्ये शेषः पतालमाययुः एवं भगवती देवी स नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् त्यैतन्मोह्यते विश्वम् सै विश्वम् प्रसूयते सा याचिता च विज्ञानम् तुष्टा रिद्धिम् प्रयच्छति व्याप्तम् त्यैतत् सकलम् ब्रह्माण्डम् मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टि भवत्यजा स्थितिम् करोति भूतानाम् सैव काले सनातनी भवकाले नृणाम् सैव लक्ष्मीर्वृद्धिप्रदा ग्रहे सैव भावे तया लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तम् पुत्रांश मति धर्मे गतिम् शुभाम्। ओम इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये फलस्तुतिर्नाम 12 अध्याय। ओम नमश्चण्डिकायै। अथ 13 अध्याय। अथ ध्यानम्। ओम बालार्कमण्डलां भासां चतुर्बाहु त्रिलोचनां पाशाङ्कुश बलाभीतिर्धारयन्तीं शिवां भजे। ओम ऋषिरुवाच एतत्ते कथितं भूप देवी महात्मुत्तमम् एवं प्रभावा स देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव निरणां भोग स्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथा स नराधिपः प्राणिपत्य महाभागम् तम् ऋषिम् संसितव्रतम् निर्विण्णो अति ममत्वेन राज्या अपहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने संदर्शनार्थं वाया नदी पुलन संस्थिता सा च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलने देव्यः कृत्वा मूर्ति महिमयम् अर्हणां चक्रुतुष्टस्य पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगात्रा श्रीकुक्षितम् एवं समाराध्यतो स्त्रीभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षम् प्राह चण्डिका। देव्योवाच यत् प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मतस्तत्प्राप्यताम् सर्वम् परितुष्टा ददामि तत्। मार्कण्डेयोवाच ततो वत्रे नृपो राज्यम् बिभ्रंशन्य जन्मनि अत्रैव च निजम् राज्यम् हतशत्रुबलम् बलात् सोऽपि वैश्यस्ततो ज्ञानम् बभ्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम्। देव्योवाच स्वल्पैर्होर्भिर्नृपते स्वम् राज्यम् प्राप्स्यते भवान् हत्वा रिपून् स्खलितम् तव तत्र भविष्यति। मृतश्च भूया सम्प्राप्य जनम् देवाद्व्यवस्यतः
सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवरी त्वया यश्च वरो असमत्तो अभिवाञ्छितः तं पृच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेयोवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् बभूवान् तर्हिता सद्यो भक्त्या तभ्यामभिष्टुता। एवं देव्या वरं लब्ध्वा सुरथा क्षत्रियर्षवः सूर्याज्जनं समासाद्य सावर्णिर्भविता मनुः। एवं देव्या वरं लब्ध्वा सुरथा क्षत्रियर्षवः सूर्याज्जनं समासाद्य सावर्णिर्भविता मनुः। क्लीं ओम। इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सुरत वैश्योर्वरप्रदानं नाम 13 अध्यायः।